एकचत्वारिंशः सर्गः अङ्गददौत्यम् आत तस्मिन् निमित्तानि दृष्ट्वा लक्ष्मणपूर्वजः सुग्रीवं सम्परिष्वज्य तदा वचनमब्रवीत् असमन्त्रमया सार्धं तथितं साहसं कृतम् एवं साहसकर्माणि न कुर्वन्ति जनेश्वराः संशये स्थाप्य मां चेदं बलं सहसविभीषणं कष्टं कृतमिदं वीरसाहसं सहसप्रिया इदानीं मा कृथा वीर एवं विधमचिन्तितं त्वयि किञ्चित् समापन्ने किं कार्यं सीतया मम भरतेन महाबाहो लक्ष्मणेन यवीयसा शत्रुघ्नेन च शत्रुघ्नः स्वशरीरेण वा पुनः त्वयि चानागते पूर्वम् इति मे निश्चिता मतिः जानतश्चापि ते वीर्यं महेन्द्रवरुणोपमा हत्वाहं रावणं युद्धे सपुत्रबलवाहनम् अभिषिच्य च लङ्कायां विभीषणमथापि च भरते राज्यमावेश्य त्यक्ष्ये देहं महाबला तमेवं वादिनं रामं सुग्रीवः प्रत्यभाषत तव भार्यापहर्तारं दृष्ट्वा राघव रावणं मर्शयामि कथं वीर जानन् पौरुषमात्मनः इत्येवं वादिनं वीरमभिनन्द्य च राघवः लक्ष्मणं लक्ष्मीसम्पन्नमिदं वचनमब्रवीत् परिगृह्योदकं शीतं वनानि फलवन्ति च पलोघं संविभज्य मम व्यूह्य तिष्ठेम लक्ष्मण लोकक्षयकरं भीमं भयं पश्याम्युपस्थितं निबर्हणं प्रवीराणां वृक्षवानररक्षसां वाताश्च परुषापावान्ति कम्पते च वसुन्धरा पर्वताग्राणि वेपन्ते पतन्ति धरणीरुहाः मेघाः क्रव्यादसङ्काशाः परुषाः परुषस्वनाः क्रूराः क्रूरं प्रवर्षन्ते मिश्रं शोणितबिन्दुभिः रक्तचन्दनसङ्काशा सन्ध्या परमदारुणा ज्वलच्च निपतत्येतद् आदित्यदग्निमण्डलम् आदित्यमभिभाष्यन्ति जनयन्तो महद्भयं दीनादीनस्वरा घोरा अप्रशस्ता मृगत्वचाः रजन्यामप्रकाशश्च सन्तापयति चन्द्रमाः कृष्णरक्तांशुपर्यन्तो यथा लोकस्य संक्षये ह्रस्वो रोक्षो प्रशस्तश्च परिमेषः सुलोहितः आदित्यमण्डले नीलं लक्ष्मणदृश्यते दृश्यन्ते च यथावच्च नक्षत्राण्यभिवर्तते युगान्तमिव लोकस्य पश्य लक्ष्मणशंसति काकाश्येनास्तथा गृध्रा नीचैः परिपतन्ति च शिवाश्चाप्यशिवावाचः प्रवदन्ति महास्वनाः शैलैः शूलैश्च खड्गैश्च विमुक्तैः कपिराक्षसैः भविष्यत्यावृता भूमिर्मांसशोणितकर्दमा क्षिप्रमद्य दुराधर्षां लङ्कां रावणपालिताम् अभियामजवेनैव सर्वतो हरिभिर्वृताः इत्येवं संवदन् वीरो लक्ष्मणं लक्ष्मणाग्रजः तस्मादवातरच्छीघ्रं पर्वताग्रान् महाबलः अवतीर्य च धर्मात्मा तस्माच्छैलाच्छ राघवः परैः परमदुर्धर्षं ददर्श बलमात्मनः सन्नह्यतसुसुग्रीवः कपिराजबलं महत् कालज्ञो राघवः काले संयुगायाभ्यचोदयत् ततः काले महाबाहुर्बलेन महतावृतः प्रस्थितः परतो धन्वी लङ्कामभिमुखः पुरीं तं विभीषणसुग्रीवो हनुमान् जाम्बवान्नलः ऋक्षराजस्तथा नीलो लक्ष्मणश्चान्वयुस्तथा ततः पश्चात्सु महती पृतनर्क्षवनौकसां प्रच्छाद्य महतीं भूमिमनुयाति स्म राघवं शैलशृङ्गाणि शतशः प्रवृद्धांश्च महीरुहान् जगृहुः कुञ्जरप्रख्या वानराः परवारणाः त्वौ त्वदीर्घेण कालेन भ्रातरो रामलक्ष्मणौ रावणस्य पुरीं लङ्कामासेदतुररिन्दमौ पताकामालिनीं रम्यामुद्यानवनशोभितां चित्रवप्रां सुदुष्टप्रापामुच्छैः प्राकारतोरणां तां सुरैरपि दुर्धर्षां रामवाक्यप्रचोदिताः यथा निवेशं सम्पीड्य न्यविशन्तवनोकृतः लङ्कायास्तोत्तरद्वारं शैलशृङ्गमिवोन्नतं रामः सहानुजो धन्वी जुगोपचरुरोधः च लङ्कामुपनिविष्टस्य रामो दशरथात्मजः लक्ष्मणानुचरो वीरः पुरीं रावणपालिताम् उत्तरद्वारमासाद्य यत्र तिष्ठति रावणः नान्यो रामाद्धितद्वारं समर्थः परिरक्षितुं रावणाधिष्ठितं भीमं वरुणेनेव सागरं सायुधैराक्षसैर्भीमैरभिगुप्तं समन्ततः लघूनां त्रासजननं पातालमिव दानवैः विन्यस्तानि च योधानां बहूनि विविधानि च तदर्शायुधचालानि तत्रैव कवचानि च पूर्वं तु द्वारमासाद्य नीलो हरिमुमुचतिः आतिष्ठत्सह मैन्देन द्विविधेन च वीर्यवान् अङ्गदो दक्षिणद्वारं चक्रासु महाबलः ऋषभेण गवाक्षेण गजेन गवयेन च हनुमान् पश्चिमद्वारं ररक्ष बलवान् कपिः प्रमाथिप्रघसाभ्यां च वीरैरन्ये च सङ्गतः मध्यमे च स्वयं गुल्मे सुग्रीवः समुपस्थितः
सह सर्वैर्हरिश्रेष्ठैः सुपर्णश्वसनोपमैः वानराणां तु 37 कोट्यः प्रख्यातयूथपाः निपीड्योपनिविष्टाश्च सुग्रीवो यत्र वानरः शासनेन तु रामस्य लक्ष्मणः स विभीषणः द्वारे द्वारे हरीणां तु कोटिं न्यवेशयत् पश्चिमेन तु रामस्य सुग्रीवः सह जाम्बवान् अदूरान्मध्यमे गुल्मे तस्थो बहुबलानुगः ते तु वानरशार्दूलाः शार्दूला इव दंशिनः गृहीत्वा द्रुमशैलाग्रान् हृष्टा युद्धाय तस्थिरे सर्वे विकृतलाङ्गूलाः सर्वे दंष्ट्रानखायुधाः सर्वे विकृतचित्राङ्गाः सर्वे च विकृताननाः दशनागबला केचित् दशगुणोत्तराः केचिन्नागसहस्रस्य बुभुवस्तुल्यविक्रमाः सन्ति चोघबलाः केचिच्छतगुणोत्तराः अप्रमेयबलाश्चान्ये तत्रासन्नर्यूथपाः अद्भुतश्च विचित्रश्च तेषामासीत् समागमः तत्र वानरसैन्यानां शलभानामिवोद्यमः परिपूर्णमिवाकाशं सञ्छन्नेव च मेदिनी लङ्कामुपनिवेष्टस्मै सम्पदद्भिश्च वानरैः शतसहस्राणां पृथग्रक्षवनौकसां लङ्काद्वाराण्योपजग्मुः अन्ययोद्धुं समन्ततः आवृतः स गिरिः सर्वैस्तस्यैः समन्तात् प्लवङ्गमैः आयुतानां सहस्रञ्च पुरीं तामभ्यवर्तत वानरैर्बलवद्भिश्च बभूव द्रुमपाणिभिः संवृता सर्वतो लङ्का दुष्प्रवेशापि वायुना राक्षसा विस्मयं जग्मुः सहसाभिनिपीडिताः वानरैर्मेघसङ्काशैः चक्रतुल्यपराक्रमैः महान् शब्दो भवत्तत्र बलोघस्याभिवर्ततः सागरस्यैव भिन्नस्य यथा स्यात् सलिलस्वनः तेन शब्देन महता सप्रकारा सुतोरणा लङ्कापचलिता सर्वा सशैलवनकानना रामलक्ष्मणगुप्ता सा सुग्रीवेण च वाहिनी बभूव दुर्धर्षतरा सर्वैरपि सुरासुरैः राघवः सन्निवेश्य वा सैन्यं संरक्षसाम्बधे सामन्त्र्यमन्त्रिभिः सार्धं निश्चित्य च पुनः आनन्तर्यमभिप्रेप्सुः क्रमयोगार्थतत्त्ववित् विभीषणस्यानुमते राजधर्ममनुस्मरन् अङ्गदं वालितनयं समाहूयेदमब्रवीत् गत्वा सौम्य दशग्रीवं ब्रूहि मद्वचनात् कपे लङ्घयित्वा पुरीं लङ्कां भयं त्यक्त्वा गवत्तव्यथा भ्रष्टश्रीगतैश्वर्य मुमूर्षो नष्टचेतना ऋषीणां देवतानां च गन्धर्वाप्सरसां तथा नागानामथ यक्षाणां राज्ञां च रजनीचरा यच्च पापं कृतं मोहादवलिप्तेन राक्षसा तस्य पापस्य सम्प्राप्ता व्युष्टिरद्य दुरासदा नूनमद्य गतो दर्पः स्वयंभो वरदानजः यस्य दण्डधरस्तेऽहं दाराहरणकर्षितः दण्डं धारयमाणस्तु लङ्काद्वारे व्यवस्थितः पदवीं देवतानां च महर्षीणां च राक्षसा राजर्षीणां च सर्वेषां गमिष्यसि मया हतः बलेन येन वै सीतां मायया राक्षसाधमा मामतिक्रामयित्वा त्वं हृतवांस्तद्विदर्शय अरक्षासमिमं लोकं कर्तास्मि निशितैश्चरैः नच्छेच्छरण्यमभ्येषि मामुपादाय मैथिलीं धर्मात्मा रक्षसां श्रेष्ठः सम्प्राप्तोऽयं विभीषणः लङ्कैश्वर्यं ध्रुवं श्रीमानयं प्राप्त्योत्यकण्टकं न हि राज्यमधर्मेण भोक्तुं क्षणमपि त्वया शक्यं मूर्खसहायेन पापेन विदितात्मना युध्यस्व वा धृतिं कृत्वा शौर्यमालम्ब्य राक्षसा मच्छैरस्त्वं रणेशान्तस्ततः पूतो भविष्यसि यद्वा विशसि लोकां स्थीन् पक्षी भूत्वा मनोजवः मम चक्षुष्पथं प्राप्य न जीवन प्रतियास्यसि ब्रवीमि त्वां हितं माख्यं क्रियतामूर्ध्वदैहिकं सुदुष्टा क्रियतां लङ्का जीवितन्ते मयि स्थितम् इत्युक्तस्ततारेय रामेणाक्लिष्टकर्मणा जगामाकाशमाविश्य मूर्तिमानिव हव्यवाट स्वोतिपत्यमुहूर्तेन श्रीमान् रावणमन्दिरं ददर्शासीनमव्यग्रं रावणं सचिवैः सह ततस्तस्याविदूरे स निपत्य हरिपुङ्गवः दीप्ताग्निसदृशस्तस्थावङ्गदः कनकाङ्गदः तद्रामवचनं सर्वामन्यूनाधिकमुत्तमं सामात्यं श्रावयामास निवेद्यातात्मनात्मना दूतोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः वालिपुत्रोऽङ्गदो नाम यदि ते श्रोत्रमागतः अहं त्वां राघवो रामः कौसल्यानन्दवर्धनः निष्टव्य प्रतियुध्यस्व नशंस पुरुषो भव हन्तास्मि त्वां सहामात्यं सपुत्रज्ञातिबान्धवं निरुद्विग्नास्त्रयो लोका भविष्यन्ति हते त्वयि देवदानवयक्षाणां गन्धर्वोरकरक्षसां शत्रुमध्योद्धरिष्यामि त्वां ऋषीणां च कण्टकं विभीषणस्य चैश्वर्यं भविष्यति हते त्वयि
न चेत् सत्कृत्य वैदेहीं प्रणिपत्य प्रदास्यसि इत्येवं परुषं वाक्यं ब्रुवाणि हरिपुङ्गवे। आमर्पवशमापन्नो निशाचरगणेश्वरः ततः स रोषतां राक्षः शशास सचिवांस्तदा गृह्यतामेष दुर्मेधा वध्यतामिति चासकृत् रावणस्य वचः श्रुत्वा दीप्ताग्निसमतेजसः जगृहुस्तं ततो घोराः चत्वारो रजनीचराः ग्राहयामास तारेयः स्वयमात्मानमात्मवान् बलं दर्शयितुं वीरो यातुधानगणे तथा स तान् बाहुद्वये सक्तानादाय पतगानिभव प्रासादं शैलसङ्काशामुत्पपातां गदस्तथा तेतरिक्षाद्विनिर्धूतास्तस्य वेगेन राक्षसाः भूमौ निपतिताः सर्वे राक्षसेन्द्रस्य पश्यतः ततः प्रासादशिखरं शैलशृङ्गमिवोन्नतं ददश्च राक्षसेन्द्रस्य वालिपुत्रः प्रतापवान् तत्पफालपदाक्रान्तं दशग्रीवस्य पश्यतः पुरा हिमवतः शृङ्गं वज्रणेव विदारितम् भङ्क्त्वा प्रासादशिखरं नाम विश्राव्यजात्मनः विनद्य सुमहानादमुत्पपात विहायसं यथयन् राक्षसान् सर्वान् हर्षयंश्चापि वानरान् स वानराणां मध्ये तु रामपार्श्वमुपागतः रावणस्तु परञ्चक्रे क्रोधं प्रासादधर्षणात् विनाशं चात्मनः पश्यन् निःश्वासपरमोऽभवत् रामस्तु बहुभिर्हृष्टनिनदद्भिः प्लवङ्गमैः वृतो रिपुवधाकाङ्क्षे युद्धायैवाभ्यवर्तत सुषेणस्तु महावीर्यो गिरिकूटोपमो हरिः बहुभिः संवृतस्तत्र वानरैः कामरूपिभिः चतुर्द्वाराणि सर्वाणि सुग्रीववचनात् कपिः प्रर्यक्रामत दुर्धर्षो नक्षत्राणेव चन्द्रमाः तेषामक्षौहिणीशतं समवेक्षवनौकसां लङ्कामुपनिविष्टानां सागरं चाभिवर्तताम् राक्षसा विस्मयं जग्मुहुस्त्रासं जग्मुस्तथा परे अपरे समरोद्धर्षा धर्षमेव प्रपेदिरे कृस्तं हि कपिभिर्व्याप्तं प्राकारापरिखान्तरं तदृशो राक्षसादीनां प्राकारं वानरीकृतम् आहाकारं प्रकुर्वन्ति राक्षसा भयमोहिताः तस्मिन् महाभिषणके प्रवृत्ते कोलाहले राक्षसराजधान्यां प्रगृह्य रक्षांसि महायुधानि युगान्तवाता इव संविचेरुः इत्यार्षे श्रीमद्रामायणे वाल्मीकियादिकाव्ये चतुर्विंशतिसहस्रकायां संहितायां युद्धकाण्डे अङ्गदधूत्यन्नाम एकचत्वारिंशत् सर्गः। जानकीकान्तस्मरणं जय जय राम राम।